ओम सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके देवी नारायणि नमोस्तुते। ओम जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः सनः पर्षदति दुर्गानि विश्वानावेव सिन्धुं दुरितात्यग्निः ताम् अग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः। अग्ने त्वं पारयानव्यो अस्मान् वस्तिभिरति दुर्गानि विश्वा ओष्य पृथ्वी बहुलान बुर्वी भवा लोकाय तमयाय शम्योः विश्वानिनो दुर्गः जातवेदः सिन्धुं ननावा दुलितातिपक्षि अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यवितातनूनाम् पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात् सधस्तात् सनः पर्षदति दुर्गानि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमेभ्यो अद्धरेषु सनाश्च होतानव्यस्य सस्सि स्वां च आग्ने तनुवं पिप्रियस्व आस्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्र विष्णोरनुसंचरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोकमिहमादयन्ताम्। ओम कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ओम दुं दुर्गायै नमः। ओम दुं दुर्गायै नमः। ओम दुं दुर्गायै नमः। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः।